जय श्री कृष्ण। चतुर्विंशः सर्गः। ततः सीतामुपागम्य राक्षस्यो विकृताननाः परुषं परुषानार्य ऊचुस्तां वाक्यमप्रियं किं त्वमन्तःपुरे सीते सर्वभूतमनोहरे महार्हशयनोपेते न वासमनुमन्यसे मानुषी मानुषस्यैव भार्या त्वं बहुमन्यसे प्रत्याहरमनोरामात् नैवं जातु भविष्यसि त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरं भर्तारमुपसंगम्य विहरस्व यथा सुखं मानुषी मानुषं तं तु राममिच्छसि शोभने राज्याद्भ्रष्टमसिद्धार्थं विक्लवं त्वमनिन्दिते राक्षसीनां वचः श्रुत्वा सीता पद्मनिभेक्षणा नेत्राभ्यामश्रुपूर्णाभ्याम् इदं वचनमब्रवीत् यदिदं लोकविद्विष्टम् उदाहरथ संगताः नैतन्मनसि वाक्यं मे किल्बिषं प्रतिभाति वः न मानुषी राक्षसस्य भार्या भवितुमर्हति कामं खादत मां सर्वाः न करिष्यामि वो वचः दीनो वा राज्यहीनो वा यो मे भर्ता स मे गुरुः तं नित्यमनुरक्तास्मि यथा सूर्यं सुवर्चला यथा शची महाभागा शक्रं समनुतिष्ठति अरुन्धती वसिष्ठं च रोहिणी शशिनं यथा लोपामुद्रा यथागस्त्यं सुकन्या च वनं यथा सावित्री सत्यवन्तं च कपिलं श्रीमती यथा सौधासं मदयन्तीव केशिनी सगरं यथा नैषधं दमयन्तीव भैमीपतिमनुव्रता तथाहमिक्ष्वाकुवरं रामं पतिमनुव्रता सीताया वचनं श्रुत्वा राक्षस्य क्रोधमूर्छिताः भर्त्सयन्ति स्म परुषैः वाक्यैरावणचोदिताः अवलीनः स निर्वाक्यः हनुमान् शिंशुपाध्रुमे सीतां सन्तर्जयन्तीस्ताः राक्षसीरशृणोत्कपिः तामभिक्रम्य संक्रुद्धाः वेपमानां समन्ततः वृषं संलिलिहुर्दीप्तान् प्रलम्भान् दशनच्छदान् ऊचुश्च परमक्रुद्धाः प्रहृह्याशु परश्वधान् ज्ञेयमर्हति भर्तारं रावणं राक्षसाधिपं संभर्स्यमाणा भीमाभिः राक्षसीभिर्वरानना सा बाष्पमुपमार्जन्ति शिंशुपां तामुपागमत् ततस्तां शिंशुपां सीता राक्षसीभिः समावृता अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता तां कृशां दीनवदनां मलिनां भरधारिणीं वत्स्यां चक्रिरे सीतां राक्षस्यस्तां समन्ततः ततस्तां विनता नाम राक्षसी भीमदर्शना अब्रवीत् कुपिताकारा कराला निर्नतोदरी सीते पर्याप्तमेतावत् भर्तुस्नेहो निदर्शितः सर्वत्राधिकृतं भद्रे व्यसनायोपकल्पते परितुष्टास्मि भद्रं ते मानुषस्थे कृतो विधिः ममापि तु वचः पत्यं ब्रुवन्त्याखुरु मैथिली रावणं भज भर्तारं सर्वरक्षसां विक्रान्तं रूपवन्तं च सुरेशमिव वासवं दक्षिणं त्यागशीलं च सर्वस्य प्रियवादिनं मानुषं कृपणं रामं
त्यक्त्वा रावणमाश्रय दिव्याङ्गरागा वैदेही दिव्याभरणभूषिता अद्य प्रभृति सर्वेषां लोकानाम् ईश्वरी भव अग्ने स्वाहा यथा देवी शचीवेन्द्रस्य शोभने किं ते रामेण वैदेही कृपणेन गतायुषा एतदुक्तं च मे वाक्यं यदि त्वं न करिष्यसि अस्मिन् मुहूर्ते सर्वास्त्वां भक्षयिष्यामहे वयम् अन्या तु विकटा नाम लम्बमानपयोधरा अब्रवीत् कुपिता वाक्यं मुष्टिमुद्यम्य गर्जति बहून्यप्रीतिरूपाणि वचनानि सुधुर्मते अनुक्रोशान् मृदुत्वा च सोढानि तव मैथिली न च न खुरुषे वाक्यं हितं कालपुरस्कृतम् आनीतासि समुद्रस्य पारमण्यैर्दुरासधं रावणान्तःपुरं घोरं प्रविष्टा चासि मैथिली अलमश्रुनिपातेन त्यज शोकमनर्थकं भज प्रीतिं प्रहर्षं च त्यजैतां नित्यधैन्यतां सीते राक्षसराजेन सह क्रीड यथा सुखं जानासि हि यथा भीरु स्त्रीणां यौवनमध्रुवं यावन्न ते व्यतिक्रामेत् तावत् सुखमवाप्नुहि उद्यानानि च रम्याणि पर्वतोपवनानि च सह राक्षसराजेन चरत्वं मदिरेक्षणे श्रीसहस्राणि ते सप्त वशे स्थास्यन्ति सुन्दरी उत्पाट्यवादे हृदयं भक्षयिष्यामि मैथिली यदि मे व्याहृतं वाक्यं न यथावत् करिष्यसि ततश्चण्डोदरी नाम राक्षसी क्रूरदर्शना भ्रामयन्ती महत्शूलम् इदं वचनमब्रवीत् इमां हरिणलोलाक्षीं त्रासोत्कम्पपयोधरां रावणेन हृतां दृष्ट्वा दौहृदो मे महानभूत् यकृत्प्लीहमथोत्पीडं हृदयं च सबन्धनम् अन्त्राण्यपि तथा शीर्षं खादेयमिति मे मतिः ततस्तु प्रगसा नाम राक्षसी वाक्यमब्रवीत् कण्ठमस्यानुशंसायाः पीडयाम किमास्यते निवेद्यतां ततो राज्ञे मानुषी सामृतेतिह नात्र कश्चन सन्देहः खादतेति स वक्ष्यति ततस्त्वजामुखी नाम राक्षसी वाक्यमब्रवीत् विशस्ये मां ततः सर्वाः समान् कुरुत पीलुकान् विभजाम ततः सर्वा विवादो मे न रोचते पेयमानीयतां क्षिप्रं लेह्यमुच्चावचं बहु ततः शूर्पणखा नाम राक्षसी वाक्यमब्रवीत् अजामुख्या यदुक्तं हि तदेव मम रोचते सुराचानीयतां क्षिप्रं सर्वशोकविनाशिनी मानुषं मां समास्वाद्य वृत्यामोथ निकुम्बिलाम् एवं सम्भर्स्यमाना सा सीतासुरसुतोपमा राक्षसीभिर्विरूपाभिः धैर्यमुत्सृज्य चारुदत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 24 सर्गः। Thanks for watching. Let's continue the spiritual journey. Jai Shri Krishna.